श्री शनैश्चर स्तवराजः। श्री गणेशाय नमः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमं। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशो पातु शिखी कण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धो संवर्तकः पातु भुजो मे भैदोऽवतु। शौरी मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वत्रो रविनन्दनः। पादो मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। रक्ष्यामेतां पठे नित्यं शौरेणामृबले युतां। सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरक्षयो विभीषणः। शिखी कण्ठनिभः नीलश्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांसगात्रास्तु शुष्को घोरो भयानकः। नीलांशुः क्रोधनो रौद्रो दीर्घसमस्रजुटाधरः। मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः। ग्रहराजः कराले च सूर्यपुत्रो रविशशिः। कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। कृतान्तो नैऋतस्थिता शशि मेरुत्कुबेरस्य ईशानः सुर आत्मभूः। विष्णुहरो गणपतिः कुमारः काम ईश्वरः। कर्ता हर्ता पालयिता राज्यभृगुराज्यदायकः। छाया श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्म विधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षतेशो ग्रहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः। महाप्रभो महाकालः कालात्मा कालकालकः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्ना शौरे छायासुतस्य यः। पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं। कृत्वा पूजा पठेन्मत्यो भक्तिमान्यः विशेषतः शनिदिने पीडा तस्य विनश्यति। जन्मलग्ने स्थिति वार्पि गोचरे कूरराशिगे। दशासु च गते शौरो तदा स्तवमिमं पठेत्। पूजयेद्यः शनिं भक्त्या समीपुष्पा शताम्बरेः। विद्यायै लोहप्रतिमा नरो दुःखादिमुच्यते। बाध्यान् ग्रहाणां च यः पठेत् तस्य नश्यति। भीतो भयादिमुच्येत् बद्धो मुच्येत् बन्धनात्। रोगी रोगादिमुच्येत् नरः स्तवमिं पठेत्। पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः। स्तवं निशम्य पार्थस्य प्रत्योक्षो भूत् शनैश्चरः। शनिश्चान्ते धृते तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येमं चकार स्तवमुत्तमं। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशो पातु शिखी कण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धो संवर्तकः पातु भुजो मे भैदोऽवतु। शौरी मे हृदयं पातु
नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वत्रो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं शौर्येणामृबले युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पल्लनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरक्षयो विभीषणः शिखिकण्ठनिभः नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मासगात्रास्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घसमस्रजुटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराले च सूर्यपुत्रो रविशशिः कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः कृतान्तो नैऋतस्थिता शशि मेरुत्कुबेरस्य ईशानः सुर आत्मभूः विष्णुहरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राजभृगुराज्यदायकः छाया श्यामलाङ्गो धनहर्ता धनप्रदः कूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षतेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना शौर्ये छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजा पठेन्मत्यो भक्तिमान्यः विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थिति वार्पि गोचरे कूरराशिगे दशासु च गते सोरो तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या समीपुष्पा शताम्बरेः विद्यायै लोहप्रतिमा नरो दुःखादिमुच्यते बाध्यान् ग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयादिमुच्येत् बद्धो मुच्येत् बन्धनात् रोगी रोगादिमुच्येत् नरः स्तवमिं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्ये पार्थस्य प्रत्योक्षो भूत् शनैश्चरः शनिश्चान्ते धृते तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवर्तकः पातु भुजो मे भैदोऽवतु शौरी मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वत्रो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं शौर्येणामृबले युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पल्लनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरक्षयो विभीषणः शिखिकण्ठनिभः नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः
दीर्घो निर्मासगात्रास्तु शुष्को घोरो भयानकः। नीलांशुः क्रोधनो रौद्रो दीर्घसमस्रजुटाधरः। मंदो मंदगतिः खंजो तृप्तः संवर्तको यमः। ग्रहराजः कराले च सूर्यपुत्रो रविशशिः। कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। कृतान्तो नैऋतस्थिता शशि मेरुत्कुबेरस्य। ईशानः सुर आत्मभूः। विष्णुहरो गणपतिः कुमारः काम ईश्वरः। कर्ता हर्ता पालयिता राजभृगुराज्यदायकः। छाया श्यामलांगो धनहर्ता धनप्रदः। कूरकर्म विधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षतेषु ग्रहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः। महाप्रभो महाकालः कालात्मा कालकालकः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्ना सौरे छायासुतस्य यः। पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। कृत्वा पूजा पठेन्मत्यो भक्तिमान्यः विशेषतः शनिदिने पीडा तस्य विनश्यति। जन्मलग्ने स्थिति वार्पि गोचरे कूरराशिगे। दशासु च गते सौरो तदा स्तवमिमं पठेत्। पूजयेद्यः शनिं भक्त्या समीपुष्पा शताम्बरेः। विद्यायै लोहप्रतिमा नरो दुःखादिमुच्यते। बाध्यान् ग्रहाणां च यः पठेत् तस्य नश्यति। भीतो भयादिमुच्येत् बद्धो मुच्येत् बन्धनात्। रोगी रोगादिमुच्येत् नरः स्तवमिं पठेत्। पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः। स्तवं निशम्ये पार्थस्य प्रत्योक्षो भूत् शनैश्चरः। शनिश्चान्ते धृते तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम्। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धो संवर्तकः पातु भुजो मे भैदोऽवतु। सौरी मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वत्रो रविनन्दनः। पादो मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। रक्षामेतां पठे नित्यं सौरेणामृबले युतां। सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरक्षयो विभीषणः। शिखिकण्ठनिभः नीलश्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मासगात्रास्तु शुष्को घोरो भयानकः। नीलांशुः क्रोधनो रौद्रो दीर्घसमस्रजुटाधरः। मंदो मंदगतिः खंजो तृप्तः संवर्तको यमः। ग्रहराजः कराले च सूर्यपुत्रो रविशशिः। कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। कृतान्तो नैऋतस्थिता शशि मेरुत्कुबेरस्य। ईशानः सुर आत्मभूः। विष्णुहरो गणपतिः कुमारः काम ईश्वरः। कर्ता हर्ता पालयिता राजभृगुराज्यदायकः। छाया श्यामलांगो
धनहर्ता धनप्रदः कूर्कर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्ष्यते सो ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना सौरे छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजा पठेन्मत्यो भक्तिमान्यः विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थिति वार्पि गोचरे कूरराशिगे दशासु च गते सोरो तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या समीपुष्पा शताम्बरेः विद्यायी लोहप्रतिमा नरो दुःखादिमुच्यते बाध्यान् च यः पठेत् तस्य नश्यति भीतो भयादिमुच्येत् बद्धो मुच्येत् बन्धनात् रोगी रोगादिमुच्येत् नरः स्तवमिं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्ये पार्थस्य प्रत्योक्षो भूत शनैश्चरः शनिश्चान्ति धृते तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवर्तकः पातु भुजो मे भैदोऽवतु शौरी मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वत्रो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरे नामृबले युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पल्लनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरक्षयो विभीषणः शिखिकण्ठनिभः नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मासगात्रास्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घसमस्रजुटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराले च सूर्यपुत्रो रविशशिः कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः कृतान्तो नैऋतस्थिता शशि मेरुत्कुबेरस्य ईशानः सुर आत्मभूः विष्णुहरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राजभृगुराज्यदायकः छाया श्यामलाङ्गो धनहर्ता धनप्रदः कूर्कर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्ष्यते सो ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना सौरे छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजा पठेन्मत्यो
भक्तिमान्यः विशेषतः शनिदिने पीडा तस्य विनश्यति। जन्मलग्ने स्थितिवार्पि गोचरे कुरराशिगे दशासु च गते सौरो तदा स्तवमिमं पठेत्। पूजयेद्यः शनिं भक्त्या समीपुष्पा शताम्बरेः। विद्यायै लोहप्रतिमा नरो दुःखादिमुच्यते। बाध्यान् च यः पठेत् तस्य नश्यति। भीतो भयादिमुच्येत् बद्धो मुच्येत् बन्धनात्। रोगी रोगादिमुच्येत् नरः स्तवमिं पठेत्। पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः। स्तवं निशम्ये पार्थस्य प्रत्योक्षो भूतशनैश्चरः। शनिश्चान्ते धृते तदा। श्री शनिश्चर रक्षा स्तवः सम्पूर्णम्।